अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रभृति रशियादेशस्य द्विदिवसीय यात्रायां स्यात्। भारत-रशियादेशयोः अन्तर्प्रशासनिकस्य आयोगस्य 27तमस्य सत्रस्य कुर्यात् सः अध्यक्षतां। सर्गेई लावरोव इत्यमुना सह अपि मेलनस्य नियतः अस्ति तदीयः कार्यक्रमः। भाजपादलस्य अध्यक्षः नितिन नवीनः अद्य कुर्यात् केन्द्रीय पदाधिकारिभिः सह समुपवेशनम्। प्रधानमन्त्री नरेन्द्र मोदी मिलितवान् शनिवासरे दलस्य नवीन कार्यकारिण्याः पदाधिकारिभिः सह। बंगाल खात्यां पनामा देशस्य ध्वजयुतः वस्तुवाहिपोतः MV ओशन विनर इत्येतत् निमज्जितः। चालकदलस्य 24 सदस्येषु द्वौ एव संरक्षितौ। भारतीय तटरक्षकबलस्य संरक्षणपरम् अस्ति अभियानं प्रवर्तमानम्। जापान देशस्य पूर्ववर्ती क्षेत्रेषु अद्य प्रातः 5.9 तीव्रतायुतं मध्यमगतिमत् भूकम्पनम् अभवत्। राजधान्यां टोक्यो नगर्यां तत्समीपवर्ती क्षेत्रेषु अपि अभवत् तत्कम्पनानुभवः। जनहानिसूचना नास्ति तावत्। भारत श्रीलंका देशयोर्मध्ये द्वयोः निकषस्पर्धयोः शृङ्खलायाः द्वितीया निर्णायिका च स्पर्धा अद्य प्रभृति कोलंबो इत्यत्र आरभेत। 1-0 इत्यन्तरालेन अग्रे वर्धमानं भारतीयं दलं विजयकामनया रणे स्यात्। अथ वार्ताः सविस्तरम्। नवदिल्लीस्थिते भाजपादलस्य मुख्यालये दलस्य नवनियुक्तानां राष्ट्रीयपदाधिकारिणां प्रथमं समुपवेशनम् अभवत्। शनिवासरे सायं प्रधानमन्त्री नरेन्द्र मोदी अपि दलस्य मुख्यालयं प्राप्तः। तत्र प्रधानमन्त्री राष्ट्रीयाध्यक्षेण नितिन नवीनेन सह अथ तदीयेन दलेन सह अपि संवादं विहितवान्। समुपवेशनं परसारभावं प्रधानमन्त्री सामाजिकसञ्चारपटले X इत्यत्र प्रकाशितवान्। तत्र तेन लिखितं यत् संघटनात्मक समुपवेशनानि नवीनविचारेषु दृष्टिभावेषु च चर्चामाध्यमानि भवन्ति। येषाम् उद्देश्यं दलस्य सुदृढीकरणं, जनैः सह सम्बन्धस्य सुदृढीकरणं च भवति। प्रधानमन्त्री लिखितवान् यत् नवीन संघटनात्मकेन दलेन सह सम्यक् संवादः सम्पन्नः। भाजपादलस्य नवनियुक्तानां राष्ट्रीयपदाधिकारिणां तत्र प्रथमे समुपवेशने आगामि विधानसभानिर्वाचनानां सज्जतासु, मतदानकेन्द्रस्तरे संघटनस्य दृढीकरणे, प्रशासनस्य योजनाः आसामान्यजनं यावत् प्रापयितुं रणनीतिषु विमर्शः सम्पन्नः। समुपवेशने वन्दे मातरम् इत्येतस्य सम्मानने ऐतिहासिकनिधौ च भाजपादलेन कांग्रेस् दलस्य निर्णयेषु विरोधः अपि अभिव्यक्तः। दलेन प्रस्तावस्य अभ्युपगमनं विधाय एतत् स्पष्टीकृतं यत् राष्ट्रगीतस्य गरिम्णा निधिना च कस्म अपि राजनीतिकसौविध्याय उत तुष्टीकरणाय सन्धिः न स्वीकरिष्यते। भाजपादलस्य अध्यक्षः नितिन नवीनः अद्यापि तावत् कुर्यात् केन्द्रीयपदाधिकारिभिः सह समुपवेशनम्। भाजपादलस्य नवनियुक्तः राष्ट्रीयपदाधिकारिणां समुपवेशनात् परं समस्तराज्यानां प्रदेशाध्यक्षैः सह अथ दलस्य गणैः सह अपि कार्यशाला आयोजिता अभवत्। एतदवधौ प्रधानमन्त्री नरेन्द्र मोदिनः सार्वजनिकजीवनस्य 25 वर्षाणां पूर्तौ भावी कार्यक्रमाणां रूपरेखाङ्कने चर्चा समभवत्। भाजपादलस्य महासचिवः विनोद तावडे एकोत्तर 2000 अक्टोबर् मासस्य 7 दिनाङ्के नरेन्द्र मोदिना गुजरातस्य मुख्यमन्त्रिशपथं समारब्धस्य अधुना यावत् 25 वर्षाणां पूर्तिं प्रकाशितवान्। एतन्निध्याय भाजपादलं सेवासङ्कल्पाभियानं प्रवर्तयेत्, यस्मिन् अभियाने मोदिनः व्यक्तित्वं, सेवाभावं च केन्द्रीकृत्य विभिन्नगतिविधयः आयोजिताः स्युः। 7 अक्टूबर 2001 को आदरणीय नरेंद्र मोदी जी ने गुजरात के मुख्यमंत्री की शपथ ग्रहण की। उसको इस 7 अक्टूबर को 25 साल पूरे हो रहे हैं।
तो भारतीय जनता पार्टी की ओर से ये सोचा गया कि हम जन्मदिन को लेकर सेवा पखवाड़ा करते हैं, तो ये 25 साल का औचित्य ध्यान में लेते हुए हम इसको एक सेवा संकल्प अभियान 1 मास का पूरे देश में ये अभियान चलाए, और जिसमें मोदी जी के व्यक्तित्व का अहम जो सेवा का भाव है उसको लेकर ये पूरे अभियान में कई गतिविधियां हो। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रभृति रशिया देशस्य द्विदिवसीयायाम् आधिकारिकयात्रायां स्यात्। इयं यात्रा रशिया देशस्य प्रथमस्य उपप्रधानमन्त्रिणः डेनिस मंटुरोव इत्येतस्य निमन्त्रणे सम्पद्यते। यात्रावधौ विदेशमन्त्री भारत रशिया देशयोः अन्तर्प्रशासनिकस्य आयोगस्य 27तमस्य समुपवेशनस्य सह अध्यक्षतां कुर्यात्। अयम् आयोगः उभयदेशयोर्मध्ये व्यापारार्थिक वैज्ञानिक प्रौद्योगिकी सांस्कृतिक सहयोग विषयैः सह सम्बद्धः वर्तते। अयं हि उभयदेशयोर्मध्ये उच्चस्तरे गृहीतनिर्णयानां विधानाय कार्यप्रणालीं सज्जां करोति, अथ सहयोगं च सुदृढीकरोति। यात्रावधौ विदेशमन्त्री डॉक्टर एस जयशंकरः रशिया देशस्य विदेशमन्त्रिणं सर्गेई लावरोव इत्येताम् अपि मिलेत्। उभौ अपि नेतारौ क्षेत्रीय वैश्विक प्रकरणेषु विचारविमर्शं कुर्याताम्। केन्द्रीय कृषिमन्त्रिणः शिवराज सिंह चौहान वर्यस्य अध्यक्षतायाम् एग्रीस्टेक इत्येतस्य डिजिटल एग्रीकल्चर मिशन इत्यस्य च मिशन फॉर आत्मनिर्भरता इन पल्सेज इत्यस्य समीक्षा अभवत्। कार्यक्रमे अनेक राज्यानां कृषिमन्त्रिणः वरिष्ठाधिकारिणः च उपस्थिताः अभवन्। एतस्मिन् उपवेशने सूचितं गतं यत् एतावता 140 कोटि संख्याकानां कृषकाणां फार्मर आईडी अर्थात् कृषक परिचय पत्रं निर्मितम् अस्ति। यद्यपि 14 कोटि संख्याकानां कृषकाणाम् अस्मिन् अभियाने योजनापरं लक्ष्यं प्रशासनस्य अस्ति। राज्येभ्यः फार्मर आईडी इति कृषक परिज्ञानपत्राणां निर्माणे तीव्रतां समानीय 100% इति कार्यसम्पादनार्थं निर्देशाः प्रदत्ताः सन्ति। उपवेशने 5 लक्षाधिकानां ग्रामाणां मानचित्राणां सज्जीकरणपरम् अथ अनेक राज्येषु डिजिटल क्रॉपिंग सर्वे इत्यस्य समारम्भनपरं संसूचनं प्रदत्तं गतं। महाराष्ट्र राज्ये 5 दिनेषु कृषकेभ्यः 14,000 कोटि रूप्यकाणां वितरणस्य अथ छत्तीसगढ़ राज्ये उत्तमस्य सस्यक्रयणस्य अपि चर्चा तत्र समजायत। एक तो एग्रीस्टेक डिजिटल एग्रीकल्चर मिशन के अंतर्गत हम किसानों की पहचान फार्मर आईडी बना रहे हैं। मुझे बताते हुए प्रसन्नता है कि 10 करोड़ 41 लाख किसानों की फार्मर आईडी बन चुकी है। अब अल नीनो के प्रभाव के बावजूद भी पिछले साल से 1% से ज्यादा इलाके में दलहन की खेती हुई है, और उस क्षेत्र में भी हम सफलता के साथ काम कर रहे हैं। राज्यों ने उसकी भी समीक्षा की है। बंगाल खात्यां यह बृहती समुद्रगत दुर्घटना समभवत्। पनामा देशस्य ध्वजयुतः MV ओशन विनर इत्याख्यः वस्तुवाही जलपोतः शनिवासरे सम्पर्कच्छेदानन्तरं जले निमग्नम् अभवत्। जलपोते 24 सदस्याः आरूढाः आसन्। एतेषु 20 चीनदेशीयाः नागरिकाः, म्यांमारदेशस्य 3 नागरिकाः, बांग्लादेशस्य च 1 नागरिकः सम्मिलिताः सन्ति। भारतीय तटरक्षकबलेन एतावता जनद्वयं संरक्षितम्। अन्येषां सदस्यानां च अन्वेषणं परं प्रवर्तमानमस्ति। अभियानं भारतीय तटरक्षकबलस्य अनुसारेण जलपोतस्य जलनिमज्जनात् पूर्वं सम्पर्कविच्छेदनस्य सूचना प्राप्ता आसीत्। ओडिशा राज्यस्य पारदीपतटात् प्रायः 40 मीलमितं दूरम् एषः जलपोतः जलमग्नः अभवत्। शुक्रवासरे ओडिशा तटात् निर्गतः एषः जलपोतः सिंगापुरदेशार्थम् आयरन् इति लौहवस्तुनयनम् आसीत्। सहायताभियानार्थं समुद्रे विद्यमानौ वरद अनमोल इत्येतौ जलपोतौ कार्यरतौ स्तः। जम्मू कश्मीर सीमायाम् आतंकवादसम्बद्धं कुचक्रं विरुध्य NIA इति अर्थात् राष्ट्रीयान्वीक्षणाभिकरणेन विशेष कार्याचरणं विहितमस्ति। अभिकरणेन श्रीनगर, कुपवाड़ा, अनंतनाग,
पुलवामा, बडगाम इत्येतादृशेषु 10 स्थानेषु सहसान्वीक्षणं कृतम्। NIA इत्यस्य अनुसारेण एतत् कार्याचरणं पाकिस्तानदेशे विद्यमानानाम् आतङ्किसञ्चालकानाम् अथ आतङ्किभ्यः स्थानीयसहायताप्रदातॄणाम् अन्वीक्षणार्थं कृतमस्ति। वस्तुतः एतस्य अन्वीक्षणस्य आरम्भः मार्च मासस्य 31 दिनाङ्के एकस्य स्थानीयसहायकस्य निगडनेन समारब्धमासीत्, यस्य च पार्श्वे हैण्ड् ग्रेनेड् एतादृशं विस्फोटशाकल्यं लब्धमासीत्। कृते अन्वीक्षणे प्राप्तानां पत्राणाम् आङ्किकीयविवरणानां च निरीक्षणं सम्प्रति क्रियमाणमस्ति। एतस्मिन् प्रकरणे अन्येषाम् अपि निगडनं सम्भवति इति अभिकरणेन संसूचितमस्ति। अपरतः जापानदेशस्य पूर्ववर्तीक्षेत्रेषु अद्य प्रातः 5.9 तीव्रतायुतं मध्यमगतिमत् भूकम्पनम् अभवत्। तत्र राजधान्यां टोक्यो नगर्यां तत्समीपवर्तीषु च क्षेत्रेषु तस्य कम्पनस्य अनुभवः अभवत्। तावत् अधुना पर्यन्तं जनहानिसूचना नास्ति। भारत-श्रीलङ्का देशयोर्मध्ये द्वयोः निकषस्पर्धयोः श्रृङ्खलायाः द्वितीया निर्णायिका च स्पर्धा अद्य प्रभृति कोलम्बो इत्यत्र आरभेत। तावत् 1-0 इति अन्तरालेन भारतीयं दलम् अग्रे वर्तते। अद्य तावत् विजयकामनया रणे स्यात्। वार्तावल्याः पुनः प्रसारितस्य कार्यक्रमस्य अद्य प्रातः 7 वादने पुनः वीक्षणं सम्भवति। ततः अधुना ज्ञापयन्तु अस्मान् एतावत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।